उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तृरनादृदासा त्वामेव नित्यमगदे शरणं गदाभूत्। उत्तानपादनृपतेः मनुनन्दन अस्य जाया बभूव सुरुचिः नितराम् अभीष्टा अन्या सुनीतिः इति भर्तुः अनादृता सा त्वामेव नित्यम् अगतिः शरणं गदा अभूत्। अङ्गेऽपि दुः सुरुचिपुत्रगमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आजिक्षिबे किल शिशुः सुतरां सुरुच्या दुःसन्ध्यजा खलु भवद्विमुखैरसूया। अङ्गे पितुः सुरुचिपुत्रगम् उत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतः अधिरोक्ष्यन् आजिक्षिबे किल शिशुः सुतरां सुरुच्या दुःसन्ध्यजा खलु भवद् विमुखैः असूया। त्वन्मोहिते पितरि पश्यति दारवस्ये दूरं दुरुक्तिनिहत सगदो निजाम्बाम् साभिस्वकर्मगतिसन्धरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंसा। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः सह गदः निजाम्बाम् सा अभि स्वकर्मगतिसन्धरणाय पुंसां त्वत्पादम् एव शरणं शिशवे शशंसा। आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षा सन्दृष्टनारदनिवेदित मन्त्रमार्गस्त्वामारराध तपसा मधुकाननान्दे। आकर्ण्य सह अभि भवद् अर्चन निश्चितात्मा भवदर्चननिश्चितात्मा मानी निरेत्य नगराद् किल पञ्चवर्षा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वाम् आरराध तपसा मधुकाननान्दे। तादे विषण्णहृदये नगरीं गदेन श्रीनारदेन परिसान्धितचित्तवृत्तौ बालस्त्वदर्पितमना क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान्। तादे विषण्णहृदये नगरीं गदेन श्रीनारदेन परिसान्धितचित्तवृत्तौ बालः त्वद् अर्पितमनाः क्रमवर्धितेन निन्ये
कठोरतपसा किल 5 मासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तिदस्त्वमुदयत् करुणार्द्रचेता त्वद्रूपचिद्रसनिलीनमदे पुरस्तादाविर्बभूविद विभो गरुडाधिरूढा तावद् तपोबल निरुच्छ्वसिते दिगन्ते देवार्तिद त्वम् उदयद् करुणार्द्रचेताः त्वद् रूप चिद्रस निलीनमदेः पुरस्ताद् आविर्बभूविद विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तदादरेण त्वद् दर्शन प्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नम् इव रूपरसायने ते तुष्टूषमाणम् अवगम्य कपोलदेशे संस्पृष्टवान् असि दरेण तदा आदरेण तावद्विबोधविमलं प्रणुवन्दमेन माभाषदास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूया सर्वोत्तरं ध्रुवपदं विनिवर्तिहीनम् तावद् विबोधविमलं प्रणुवन्दं येनम् आभाषदाः त्वम् अवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवर्तिहीनम् इत्यूचुषी त्वयि गदे नृपनन्दनोऽसावानन्दिताखिलजनो नगरीमुपेता रेमे चिरं भवदनुग्रहपूर्णकामस्तादे गदे च वनमाधृतराज्यभारा इति ऊजुषि त्वयि गदे नृपनन्दनः असौ आनन्दित अखिलजनः नगरीम् उपेतः रेमे चिरं भवद् अनुग्रहपूर्णकामः तादे गदे च वनम् आधृत राज्यभारः यक्षेण देव निहदे पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदयाद्धनदादुपेताद् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा यक्षेण देव निहदे पुनः उत्तमे अस्मिन् यक्षैः सह युद्धनिरतः विरतः मनुक्त्या शान्त्या प्रसन्नहृदयाद् धनदाद् उपेताद् त्वद्भक्तिमेव सुदृढाम् आवृणोद् महात्मा अन्धे भवत्पुरुषनीतविमानयाधो मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधिस्त्वं वादालयादिबनिरुन्धि ममामयौगान् अन्ते भवद् पुरुषनीतविमानयातः मात्रासमं ध्रुवपदे मुदितः अयम् आस्ते एवं स्वभृत्यजनपालनलोलधीः त्वं वातालयादिव निरुन्धि मम आमयौगान्